गजाननं भूतगणातिसेवितं कपेतजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। ॐ श्री दुर्गाय नमः। ॐ श्री दुर्गाय नमः। दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच। शतनाम प्रवक्ष्यामि शृणु कमलानने यस् प्रसादमात्रेण दुर्गा वृता भवेत् सते। ॐ सते सा देवी भववृता भवानी भवमोचनी आर्या दुर्गा जया जादाति नेत्रा शूलधारिणी पिनाकधारिणी चित्रा चन्द्रघण्टा महातपा मनोबुद्धिरहङ्कारा चित्रूपातिता जिते सर्वमन्त्रमयी सता सत्यानन्दस्वरूपिणी अनन्ता भावनी भाव्या भव्या सदा गते शाम्भवी देवमाता च शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती ब्राह्मण परिमधाना कलमञ्जीररञ्जनी अमे विक्रमा क्रूरा सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मणी माहेश्वरी जैन्द्रे कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मी च पुरुषाकृति विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुम्भ शुम्भ हननी महिषासुरमर्दिनी मधुकैटभहन्त्री च चण्डमुण्ड विनाशिनी सर्वासुरविनाशा च सर्वदानवघातिनी सर्वसहस्रमयी सद्या सर्वाशस्त्रधारिणी तथा अनेक सहस्रहस्ता च अनेक शस्त्राशस्त्रधारिणी कुमारी च कन्या च कैशोरी युवती यति अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी नारायणी भद्रकाली विष्णु माया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी इदं यम इदं प्रपेण नित्यं दुर्गा नाम शताष्टकं न साधं विदिते देवी त्रिभुलोकेषु पार्वती धनं धान्यं सुता जयं हस्तिनमेव च चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतीं। कुमारी कुमारी पूजयित्वा तु ध्यात्वा देवी सुरेश्वरीं पूजयेत् परया भक्त्या पठेनां शताष्टकं तस्य सिद्धिर्भवेत् देवी सर्वे सुरवरैरपि राजानौ दास्ता यान्ति राज्यश्रियमवाप्नुयात्। गोचनालङ्कुङ्कुमेण सिन्दूरकर्पूरमधुत्रेणं विलिख्यं यन्त्रं विज्ञापितिज्ञौ भवे सदा धार्यते पुरारी भामावस्या निशामग्रे चन्द्रे सत्विषां गते विलिख्यं प्रपठेत स्तोत्रं स भवे सम्पदा पदम् इति विश्वसारतन्त्रे दुर्गा अष्टोत्तरशतनाम स्तोत्रं समाप्तम्।